अथ श्रीमत्शङ्कराचार्य विरचितं भोजगोविन्दम् सप्तमः श्लोकः। बालस्तावत् क्रीडाशक्तः, तरुणस्तावत् तरुणीशक्तः, वृद्धस्तावत् चिन्ताशक्तः, परमे ब्रह्मणि कोऽपि न शक्तः। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते, भज गोविन्दं मूढमते। मनुष्यजीवनं नश्वरं, यात्रापथः सुदीर्घः सुगमः च अनया सूक्ष्मविचारबुद्ध्या सह असाध्यं साधयितुं सक्षमः भवति, ईश्वरलाभः च सम्भवति। परन्तु इदं महत् आश्चर्यं, सः तस्य अन्तर्निहितशक्तिं जागृतां न कृत्वा ऐन्द्रजालिकमायया पश्चात् धावति। कामना लालसा वासना च मनुष्यं मोहग्रस्तं करोति। बाल्ये क्रीडां प्रति आग्रहान्वितः भवति मनुष्यः, क्रमशः शीशः कैशोरं कैशरात् युवावस्थां प्राप्नोति। युवावयसि स्वर्णिमस्वप्नेन उल्लसितः तिष्ठति, कल्पनायाः सौधं निर्माति, कामिनी काञ्चनयः पश्चात् धावति, नारीसौन्दर्यं तं प्रलोब्धं करोति, सः मायाजालेन निबद्धः भवति। मुनिऋषयः अपि पथभ्रष्टाः भवन्ति, एकदा श्रीकृष्ण महर्षिनारदः च किमपि स्थानं गच्छत, पथि नारदमायाः स्वरूपं किम् इति प्रभुं पृष्टवान्, कियत् समयः सः तूष्णीं स्थितवान्, अतः परम् अकथयत्, अहं तृषार्थः अस्मि, त्वं मत्कृते जलम् आनेतुं समर्थः भविष्यति वा? नारद तत्क्षणात् जलम् आनेतुं गतवान्, एकस्य गृहस्य समीपम् आगत्य मृदु आगतम् अकरत्, द्वारं यदा उद्घाटितवान् तदा एकाम् अपूर्वां सुन्दरीं नारीं दृष्ट्वा तस्य रूपलावण्येन मुग्धः सञ्जात, श्रीकृष्णस्य कृते जलं नेतुं विस्मृतवान्। सः रमणी इति अनेन सह इति अनया सह नारदस्य सम्पर्कः वर्धितः सञ्जातः, अतः परं विवाह सञ्जात, सन्तानसन्ततिः सञ्जाता, कियत्कालात् परं ग्रामे भयङ्करी वन्या आगता, ग्रामः प्लावितः सञ्जातः, वन्यायाः रक्षां पातुं नारद पत्नी सन्तानसन्तति च सर्वे जीवनरक्षार्थं धावितवन्तः। ओहो प्रखरस्रोतस, स पत्नी सन्तानसन्ततिं च रक्षितुं न अपारयत्, सर्वे वन्याजले भासमानसन्त अन्तर्हिता सञ्जातः। नारदः दारुणदुःखेन म्रियमाणसन् क्रन्दितुम् आरब्धवान्, कियत्कालात् अनन्तरं स्वयं श्रीकृष्णः तत्र उपस्थितवान्, जलं च पातुम् इष्टवान्, नारदः सर्वं रहस्यम् अवगतवान्। श्रीकृष्णस्य चरणयः पतित्वा, हि प्रभ मां मोहमायात उद्धारं करोतु, युवावस्थायाः पश्चात् वार्धक्यम् आगच्छति, अयं जीवनस्य सायङ्कालः, समस्तसांसारिकबन्धनं विहाय प्रभो पादम्बुजे शरणं नीतवान्। एकदा एकजनः कबीरस्य समीपे उपस्थितसन् पृष्टवान्, ईश्वरप्राप्तेः कः उपाय? एतत् श्रुत्वा कबीरः तूष्णीं स्थितवान्, सायङ्कालकारणात् वातायनम् उद्घाटयन् सतं जनम् अकथयत्, सूर्यास्तः सञ्जातः। एतत् श्रुत्वा स आसनात् उत्थाय कबीरं प्रणामं कृतवान्। समीपे स्थिताः सज्जनाः चिन्तयन्ति, अयं जन किं पृष्टवान्, कबीर तस्य उत्तरेण किम् अकथयत्। ते कबीरं पृष्टवान् यत्
भवान् तस्य जनस्य प्रश्नं किमर्थं सम्यक्तया न उत्तरितवान्। यथार्थोत्तरम् अनेन दत्तम् इति कबीरेण यदा कथितं तदा सर्वे संशये पतित्वा तस्य जनस्य पश्चाद्धावनं कृतवन्तः, पृष्टवन्तः च भवान् कबीरस्य उत्तरेण सन्तुष्ट वा? आम् इति अयं नरः अकथयत्, मम जीवनस्य सायङ्कालः आगतः, समस्तमोहमायां छिन्नं कृत्वा प्रभः शरणापन्नः भव, समय उपस्थित इति प्रभु मां स्मरितवान्। रमणमहर्षि तस्य समीपे एतादृशी स्थितिः अपि दृश्यते। एकदा आन्ध्रप्रदेशस्य एकः युवा तस्य समीपम् आगतवान्। स महर्षिं पृष्टवान्, हे प्रभ, अहं मक्ष इति अस्य अर्थः किम् इति ज्ञातुम् इच्छामि। अहं वेदान्तविषये बहुदिनं यावत् अध्ययनं कृतवान्, अनेकान् सज्जनान् च साक्षात् कृतवान्, परन्तु सर्वेषां मतं भिन्नं, मार्गः च भिन्नः। अहं कस्मिंश्चित् सिद्धान्ते उपनीतः न सञ्जातः। महर्षिस्मितहास्यं प्रकटयन् अकथयत्, त्वं यत् जानासि तत् समीचीनम् एव, यथा त्वम् आगतः तथा गच्छ। अधिकाधिकः भक्ता तत् श्रुत्वा हासं कृतवन्तः। युवा किं कथयिष्यति इति चिन्तयितुं न अपारयत्। रमणमहर्षिः प्रकोष्ठात् निर्गत्य अपेक्षां कृतवान्, दुःखमनसि उपस्थितान् भक्तान् पृष्टवान्, अहं स्वस्य सुखस्वाच्छन्द्यं प्रति ध्यानं न प्रयच्छन् यद्दूरं धावमानसन् आगत। प्रभा श्रीमुखात् मोक्षसम्बन्धेन किञ्चित् ज्ञातुम् अहं यथा आगत तथा गमिष्यामि इति कथनं किं समीचीनं? भक्तेषु एक अकथयत्, नहि नहि अयं न परिहास, इदं यथार्थमुत्तरम्, अहं को अस्मि इति एव मोक्षस्य सहजम् उत्तरं। भवान् पृष्टवान् यत् अहं कस्मिन् मार्गे गमिष्यामि। प्रभ उत्तरम् आसीत्, त्वं यथा आगत तथा गच्छ, अस्य अयमेव सार, गभीर चिन्तनं कुरु। यस्मिन् मार्गे त्वम् आगत असि तस्मिन् प्रति अग्रेसर, अनेन मोक्षलाभ सहज सुगम च भवति। वन्दे गुरु परम्पराम्। ओ